गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। सान्द्रानन्दादनो हरिणनुपुरा दैवासुरे शङ्करे कर्तृत्ता अभिकर्मशेषवसदो येदेन याता गदीं देक्षां भूदलजन्मनां दिदिभुवां भारेण दूरार्तिता भूमिः प्राभविरिञ्जमाश्रितपदं देवैः पुरावागतैः आहा दुर्जनभूरिभारमदितां पातो नितौ पातुकाम् एतां बालय हन्त मे विवशतां सम्भृच्छ देवानिमान् इत्यादि प्रचुरप्रलाभविवशाम् आलोक्य दादामहीं देवानां वदनानि वीक्ष्य परितो तथ्यौ भवन्तं हरे ऊचे चाम्बुजभूरमूणैः सुराः सत्यं दरिद्रावचो नन्वस्या भवतां सरक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरा वयमितो गत्पो भयो वारिधिं नत्वा तं स्तुमहे जवात् इति ययुः सागं तवाकेतनम् दे मुक्तानिलशालि दुक्तजलतेः धीरं कदा सङ्कताः यावत् तत्पथचिन्तनैकमनसः तावत् सबाधो जबूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम् जाने दीनदशामकं दिविशदां भूमेश्च भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समक्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवातमिति त्वदीयवचनं पातो जबूरुचिवा श्रुत्वा कर्णरसायनं तव वचस् सर्वेषु निर्वापित स्वान्देष्वि सगदेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्नित्यपुण्योत्तरे धन्यां देवगनन्दनाम् उदवहत् राजा ससूरात्मजः उत्वाह वसिदौ दधीय सहजग कंसोदसम्मानयन् एतौ सुददया कदः पतिरदे व्योमोतया त्वत्किरा अस्या स्वामदिदुष्टमष्टमसुदो हन्देदि हन्देरितः चन्द्रासा सदुहन्तु मन्दिकगतां तन्वीं कृपाणीमदात् गृह्णानश्चिकुरेषु तां कलमतिः सौरेश्चिरं सात्मनैः नो मुञ्चन् पुनरात्मचार्पणकिरा प्रीदोदयातो गृहान् आप्यं त्वत्सगजं ददार्पितमभि स्नेहेन नाहन्नसो दुष्टानामभिदेव पुष्टकरुणा दृष्टा हि धीरे गता तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरासुरा च यदवो जानासि किं न प्रभो मायावी सहरीर्भवत्पथकृते भावि सुरप्रार्थनात् इत्याकर्ण्य यदूनदूदुनदसौ सौरे च सूनूनहन् प्राप्ते सप्तमगर्भधा महिपतौ त्वत्प्रेरणान्मायया नीते माधवरोगिणीं त्वमभिभोः सच्चित्सुगैकात्मकः देवक्या जडरं विवेशितविभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोकपटलीं भक्तिं वरां देहि मे। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।